ॐ श्रीगणेशाय नमः। बुम्बुधाय नमः। बुधपञ्चविंशतिनामस्तोत्रम्। ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टुप्छन्दः बुधो देवता। बुधप्रीत्यर्थं पाठे विनियोगः। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः। प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः। ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः। विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः। चन्द्रात्मजो विष्णुरूपे ज्ञानिज्ञो ज्ञानिनायकः। ग्रहपीडाहरोदार पुत्रधान्यपशुप्रदः। लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः। पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तद्दिने वा पठेद्यस्तो लभते समनोगतम्। ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टुप्छन्दः बुधो देवता। बुधप्रीत्यर्थं पाठे विनियोगः। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः। प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः। ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः। विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः। चन्द्रात्मजो विष्णुरूपे ज्ञानिज्ञो ज्ञानिनायकः। ग्रहपीडाहरोदार पुत्रधान्यपशुप्रदः। लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः। पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तद्दिने वा पठेद्यस्तो लभते समनोगतम्। ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टुप्छन्दः बुधो देवता। बुधप्रीत्यर्थं पाठे विनियोगः। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः। प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः। ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः। विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः। चन्द्रात्मजो विष्णुरूपे ज्ञानिज्ञो ज्ञानिनायकः। ग्रहपीडाहरोदार पुत्रधान्यपशुप्रदः। लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः। पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति। तद्दिने वा पठेद्यस्तो लभते समनोगतम्। ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य
प्रजापतिर्ऋषिः त्रिष्टोच्छन्दः बुधो देवता बुधप्रीत्यर्थं पाठे विनियोगः ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपे ज्ञानिज्ञो ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तो लभते समनोगतम् ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टोच्छन्दः बुधो देवता बुधप्रीत्यर्थं पाठे विनियोगः ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपे ज्ञानिज्ञो ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तो लभते समनोगतम् ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टोच्छन्दः बुधो देवता बुधप्रीत्यर्थं पाठे विनियोगः ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपे ज्ञानिज्ञो ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तो लभते समनोगतम् ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टोच्छन्दः बुधो देवता बुधप्रीत्यर्थं पाठे विनियोगः ॐ बुधो बुद्धिमतां श्रेष्ठो
बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानिज्ञो ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तो लभते समनोगतम् ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टोच्छन्दः बुधो देवता बुधप्रीत्यर्थं पाठे विनियोगः ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानिज्ञो ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तो लभते समनोगतम् ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टोच्छन्दः बुधो देवता बुधप्रीत्यर्थं पाठे विनियोगः ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानिज्ञो ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तो लभते समनोगतम् ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टोच्छन्दः बुधो देवता बुधप्रीत्यर्थं पाठे विनियोगः ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता च
सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानिज्ञो ज्ञानिनायकः ग्रहपीडाहरो दारो पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तो लभते समनोगतम् ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टोच्छन्दः बुधो देवता बुधप्रीत्यर्थं पाठे विनियोगः ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानिज्ञो ज्ञानिनायकः ग्रहपीडाहरो दारो पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तो लभते समनोगतम् ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टोच्छन्दः बुधो देवता बुधप्रीत्यर्थं पाठे विनियोगः ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानिज्ञो ज्ञानिनायकः ग्रहपीडाहरो दारो पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशतिनामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तो लभते समनोगतम् ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टोच्छन्दः बुधो देवता बुधप्रीत्यर्थं पाठे विनियोगः ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपी ज्ञानिज्ञो ज्ञानिनायकः ग्रहपीडाहरो दारो पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो
गुणदो गुणिवत्सलः पञ्चविंशति नामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तो लभते समनोगतम्। ॐ अस्य श्रीबुधपञ्चविंशतिनामस्तोत्रस्य प्रजापतिर्ऋषिः त्रिष्टोच्छन्दः बुधो देवता बुधप्रीत्यर्थं पाठे विनियोगः। ॐ बुधो बुद्धिमतां श्रेष्ठो बुद्धिदाता धनप्रदः प्रियङ्गुकलिकाश्यामः कञ्जनेत्रो मनोहरः ग्रहोपमो रोहिणेयो नक्षत्रेशोदयाकरः विरुद्धकार्यहन्ता च सौम्यो बुद्धिविवर्धनः चन्द्रात्मजो विष्णुरूपे ज्ञानिज्ञो ज्ञानिनायकः ग्रहपीडाहरोदार पुत्रधान्यपशुप्रदः लोकप्रियः सौम्यमूर्तिर्गुणदो गुणिवत्सलः पञ्चविंशति नामानि बुधस्यैतानि यः पठेत् स्मृत्वा बुधं सदा तस्य पीडा सर्वा विनश्यति तद्दिने वा पठेद्यस्तो लभते समनोगतम्।